ॐ गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः एकविंशोऽध्यायः। विदुर उवाच स्वयंभुवस्य च मनोः वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैदिरे प्रजाः प्रियव्रतोत्तानपादो सुतौ स्वयंभुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीम् तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्धमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कतिधा वीर्यं तन्मे शुश्रूषवे वध रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मण सुतः यथा ससर्ज भूतानि लब्ध्वा भार्यां च मानवीं मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषं तावत् प्रसन्नो भगवान् पुष्कराक्षः कृते युगे दर्शयामास तं क्षत्तः शाब्दं ब्रह्म तदद्वपुः स तं विरजमर्काभं सितपद्मोत्पलसृजं स्निग्धनीलालकव्रात वक्त्राब्जं विरजोऽम्बरम् किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मितेक्षणं विन्यस्तचरणाम्बोजम् अंसदेशे गरुत्मतः दृष्ट्वा के अवस्थितं वक्षश्रियं कौस्तुभकन्धरं जातहर्षोपतन्मूर्ध्ना क्षितौ लब्धमनोरथः गीर्भिस्त्वभ्यगृह्णात् प्रीति स्वभावात्मा कृताञ्जलिः। ऋषिरुवाच जुष्टं बथाध्या किल सत्वराशेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्धर्शनं जन्मभिरीढ्य सद्भिः आशासते योगिनो रूढयोगाः ये मायया ते हतमेधसस्वत् पादारविन्दं भवसिन्धुपोतम् उपासते कामलवाय तेषां राशीशकामान् निरयेऽपि ये स्युः तथा स चागं परिवोढुकामः समानशीलां गृहं ये दधेनुम् उपेयिवान्मूलमशेषमूलं दुराशयः कामदुगाङ्घ्रिपस्य प्रजापतेस्ते वचसाधीशतन्त्या लोकः किलायं कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यं लोकांश्च लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरणाथ पत्रं परस्परं त्वद्गुणवादसीदु पीयूषनिर्यापितदेहधर्माः न ते जराक्षभ्रमिरायुरेषां त्रयोदशारं त्रिशतं षष्टिपर्व षण्णीम्यनन्तच्चदियत्रिनाभि करालस्रोतो जगदाचिद्य तावत्
एकस्वयं सञ्जगतः सिसृक्षया द्वितीययात्मन्नधियोगमायया सृजस्यधः पासि पुनर्ग्रसिष्यसि यतोर्ननाभिर्भगवन् स्वशक्तिभिः नैतद्बतादीशपदं तवेप्सितं यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वपि यर्हि मायया लसत्तुलस्या तनुवा विलक्षितः तं त्वानुभूत्योपरतक्रियार्थं स्वमायया वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीयपाद सरोजमल्पीयसि कामवर्षम् ऋषिरुवाच इत्यव्यलीकं प्रणुतोऽब्जनाभः तमाभभाषे वचसामृतेन सुपर्णपक्षोपरिरोचमानः प्रेमस्मितोद्वीक्षणविभ्रमद्ब्रूः। श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यथर्थमात्मनियमैः त्वयैवाहं समर्चितः न वै जातुमृषैव स्यात् प्रजाध्यक्षमदर्हणं भवद्विदेष्वतितरां मयि संगृभीतात्मनां प्रजापतिसुतः सम्रान् मनुर्विख्यातमङ्गलः ब्रह्मावर्तं यो दिवसन् शास्ति सप्तार्णवां महीं सचेह विप्रराजर्षिः महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वां परश्वोद्धर्मकोविदः आत्मजामसि तापाङ्गीं वयशीलगुणान्वितां मृगयन्तीं पतिं दास्यात् अनुरूपाय ते प्रभो समाहितं ते हृदयं यत्रेमान् परिवत्सरान् सा त्वां ब्रह्मन् नृपवधूः कामं माशु भजिष्यति यात आत्मभृतं वीर्यं नवदा प्रसविष्यति वीर्ये त्वधीये ऋषयः आदास्यन्त्यञ्जसात्मनः त्वं च सम्यगनुष्ठाय निदेशं मवुषतमः मयि तीर्थीकृता शेष क्रियार्थो मां प्रपत्स्यसि कृत्वा दयां च जीवेषु दत्त्वा चाभयमात्मवान् मयि आत्मानं सहजगद् द्रक्ष्यस्यात्मनि चापि मां सहाहं स्वां शकलया त्वद्वीर्येण महामुनि तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहिताम्। मैत्रेय उवाच एवं तमनुभाष्यात् भगवान् प्रत्यगक्षजः जगामबिन्दुसरसः सरस्वत्या परिश्रितात् निरीक्षतस्तस्य ययावशेष सिद्धेश्वराभिष्टुतसिद्धमार्गः आकर्णयन् पत्ररतेन्द्रपक्षैः उच्चारितं स्तोमम् उदीर्णसाम अत सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनुष्यन्धनमास्ताय शातकौम्भपरिच्छदम् आरोप्य स्वां दुहितरं सभार्यः पर्यटन्महीं तस्मिन् सुदन्वन्नहनि भगवान् यत्समादिशत् उपायादाश्रमपदं मुनेः शान्तव्रतस्य तत् यस्मिन् भगवतो नेत्रात् न्यपतन्नश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नेऽर्पितया भृशम् तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं
पुण्यं शिवामृतजलं महर्षिघनसेवितं पुण्यद्रुमलताजालैः कूजत्पुण्यमृगद्विजैः सर्वऋतुफलपुष्पाढ्यं वनराजे श्रियान्वितं मत्तद्विजगणैर्गुष्टं मत्तभ्रमरविभ्रमं मत्तबर्हि नटाटोपम् आह्वयन्मत्तकोकिलं कदम्बचम्पकाशोक करञ्जबगुलासनैः कुन्दमन्दारकुटजैः चूतपोदैरलङ्कृतं कारण्डवैप्लवैर्हंसैः कुररैर्जलकुक्कुटैः सारसैश्चक्रवाकैश्च चकोरैर्वल्गुकूजितं तथैव हरिणैः क्रोडैः श्वाविद्गवयकुञ्जरैः गोपुच्चैर्हरिभिर्मर्कैः नकुलैर्नाभिभिर्वृतं प्रविश्य तत्तीर्थवरम् आदिराजः सहात्मजः दधर्ष मुनिमासीनं तस्मिन् हुतहुताशनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नातिक्षामं भगवतः स्निग्धापाङ्गावलोकनात् तद्व्याहृतामृतकला पीयूषश्रवणेन च प्रांशुं पद्मपलाशाक्षं जटिलं चीरवाससम् उपसंश्रित्य मलिनं यतार्हणमसंस्कृतम् अतोटजम्बुपायातं नृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णात् प्रतिनन्द्यानुरूपया गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशम् इत्याहश्लक्ष्णया गिरा नूनं सङ्क्रमणं देव सतां संरक्षणाय ते वदाय च सतां यस्त्वं हरे शक्तिर्हि पालिनी योऽर्केन्द्वग्नीन्द्रवायूनां यमधर्मप्रचेतसां रूपाणि स्थानाधत्सि तस्मै शुक्लाय ते नमः नयधारतमास्ताय जैत्रं मणिगणार्पितं विस्फूर्जच्चण्डको दण्डो रतेन त्रासयन्नघान् स्वसैन्यचरणक्षुण्णं वेपयन्मण्डलम्बुवः विकर्षन् बृहतीं सेनां पर्यटस्यंशुमानिव तथैव सेतवः सर्वे वर्णाश्रमनिबन्धनाः भगवद्रचिता राजन् विध्येरन् भतदस्युभिः अधर्मश्च समेध्येत लोलुपैर्व्यङ्कुशैर्नृभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनङ्क्ष्यति अतापि पृच्छे त्वां वीर यदर्थं त्वं इहागतः तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदा। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 21 सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।